ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम् ॐ दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्य ब्रवीद् रामोऽगस्त्यो भगवांस्तदा ॐ राम राम महाबाहो शृणुगुह्यं सनातनम् येन सर्वानरीर्वत्स समरे विजयस्यसे ॐ आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपन्नित्यमक्षयं परमं शिवम् ॐ सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् ॐ रश्मिवन्तं समुद्यन्तं देवासुरनमस्कृतम् पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् ॐ सर्वदेवात्मको येषा तेजस्वी रश्मिभावनः एष देवासुरगणाल्लोकान् पातिगवस्तिभिः ॐ एष ब्रह्मा च विष्णुश्च शिवस्कन्दप्रजापतिः महेन्द्रो धनदःकालो यमः सोमो यपाम्पतिः ॐ पितरो वसवः साध्या अश्विनो मरुतो मनुः वायुर्वह्निप्रजाप्राणो ऋतुकर्ता प्रभाकरः ॐ आदित्यः सविता सूर्यो खगः पूषा गवस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः ॐ हरिदस्व सहस्रार्ची सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भस्त्वष्टा मार्कण्डकोऽसुमान् ॐ हिरण्यगर्भः शिशिरस्तपनो हस्करो रविः अग्निगर्भोदिते पुत्रा शङ्खः शिशिरनाशनः ॐ व्योमनाथस्तमो वेदीर्यजः सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीतिप्लवङ्गमः ॐ आतपी मण्डली मृत्यो पिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः ॐ नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते ॐ नमः पूर्वाय गिरये पश्चिमायाद्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः ॐ जयाय जय भद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः ॐ नमः उग्राय वीराय सारङ्गाय नमो नमः नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते ॐ ब्रह्मेशानाच्युतेशाय शूरायादित्यवर्चसे भास्वते सर्वभक्षाय रुद्राय वपुषे नमः ॐ तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः ॐ तप्तचामीकरावाय हरये विश्वकर्मणे नमस्तमोभिनिघ्नाय रुचये लोकसाक्षिणे ॐ नाशयत्ये समीभूतं तमेव सृजति प्रभुः पायत्ये सतपत्ये शहरुषत्ये सगवस्तिभिः ॐ एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् ॐ देवाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः ॐ एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव ॐ पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतद्विगुणितं यत्त्वा युद्धेषु विजयिष्यसि ॐ अस्मिन् क्षणे महाबाहो रावणं त्वं जयिष्यसि एवमुक्त्वा ततो गस्त्यो जगाम स यथागतम् ॐ एतत् श्रुत्वा महातेजानुष्टशोको भवत्तदा धारयामास सुप्रीतो राघवप्रयतात्मवान् ॐ आदित्यं प्रेक्ष्य जप्वेदं परं हर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुराधाय वीर्यवान् ॐ रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागमत् सर्वयत्नेन माता वृतस्तस्य वदे भव
स्वाहा ॐ अथर्ववीरवदन्निरीक्ष्य रामम् मुदितमनः परमम् प्रविश्यमाणः निशिचरपदि संशयम् विदित्वा सुरगणमध्यगतो वचस्वरेति स्वाहा।